पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधित्स किल मत्स्यरूपम् सत्यव्रतस्य द्रमिळाधिपर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यथा कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पति दृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् उत्कूर्णमानः शरणं ययौ त्वाम् धरां त्वदादेशकरीम् अवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् छशाकृतिं योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो निर्वरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यं मनुमादधानः क्रोधाधयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्जये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।